जो पंच परमेष्ठी भगवान की जय। चलो चौबीसों तीर्थंकर भगवान की जय। भक्तामर स्तोत्र। आदिनाथाय नमः। नमोस्तु भगवन्, नमोस्तु भगवन्। कल्पान्तकाल पवनोद्धता वह्निकल्पं दावानलं ज्वलितमुज्ज्वल मुस्फुलिङ्गं विश्वं जिगत्सुमिव सन्मुखमापतन्तं त्वन्नाम कीर्तनजलं शमयत्यशेषं। कल्पान्तकाल पवनोद्धता वह्निकल्पं दावानलं ज्वलितमुज्ज्वल मुस्फुलिङ्गं विश्वं जिगुत्सुमिव सम्मुखमापतन्तं त्वन्नाम कीर्तनजलं शमयत्यशेषं। कल्पान्तकाल पवनोद्धता वह्निकल्पं दावानलं ज्वलितमुज्ज्वल मुस्फुलिङ्गं विश्वं जिगत्सुमिव सन्मुखमापतन्तं त्वन्नाम कीर्तनजलं शमयत्यशेषं। कल्पान्तकाल पवनोद्धत वह्निकल्पं दावानलं ज्वलितमुज्ज्वलमुस्फुलिङ्गं विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नाम कीर्तनजलं शमयत्यशेषं। कल्पान्तकाल पवनोद्धत वह्निकल्पं दावानलं ज्वलितमुज्ज्वलमुस्फुलिङ्गं विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नाम कीर्तनजलं शमयत्यशेषं। कल्पान्तकालपवनोद्धतवह्निकल्पं दावानलं ज्वलितमुज्ज्वलमुस्फुलिङ्गं विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नाम कीर्तनजलं शमयत्यशेषं। कल्पान्तकालपवनोद्धतवह्निकल्पं दावानलं ज्वलितमुज्ज्वलमुस्फुलिङ्गं विश्वं जिगत्सुमिव सम्मुखमापतन्तं त्वन्नाम कीर्तनजलं शमयत्यशेषं। रक्तेक्षणं समदकोकिल कण्ठनीलं क्रोधोद्धतं फणिनमुत्पन्नमापतन्तं आक्रामतिक्रमयुगेन निरस्तशङ्कस्त्वन्नाम नागधमनी हृदि यस्य पुंसः। रक्तेक्षणं समदकोकिल कण्ठनीलं क्रोधोद्धतं फणिनमुत्पन्नमापतन्तं आक्रामतिक्रमयुगेन निरस्तशङ्कस्त्वन्नामनागधमनी हृदि यस्य पुंसः। रक्तेक्षणं समदकोकिल कण्ठनीलं क्रोधोद्धतं फणिनमुत्पन्नमापतन्तं आक्रामतिक्रमयुगेन निरस्तशङ्कस्त्वन्नामनागधमनी हृदि यस्य पुंसः। रक्तेक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्पन्नमापतन्तं आक्रामतिक्रमयुगेन निरस्तशङ्कस्त्वन्नामनागधमनी हृदि यस्य पुंसः। रक्तेक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्पन्नमापतन्तं आक्रामतिक्रमयुगेन निरस्तशङ्कस्त्वन्नाम। नागदमनि हृदयस्य पुंसः। रक्तेक्षणं समदकोकिलकण्ठनीलं क्रोधोद्धतं फणिनमुत्पणमापतन्तम् आक्रामते क्रमयुगेन निरस्तशङ्कस्त्वन्नामनागदमनि हृदयस्य पुंसः। जय बोलो जिनवाणी माता की जय।